ओं नारायणाय नमः। ओं माधवाय नमः। ओं गोविन्दाय नमः। ओं विष्णवे नमः। ओं मधुसूदनाय नमः। ओं त्रिविक्रमाय नमः। ओं वामनाय नमः। ओं श्रीधराय नमः। ओं ऋषिकेशाय नमः। ओं पद्मनाभाय नमः। ओं दामोदराय नमः। ओं वासुदेवाय नमः। ओं सङ्कर्षणाय नमः। ओं प्रद्युम्नाय नमः। ओं अनिरुद्धाय नमः। ओं पुरुषोत्तमाय नमः। ओं अधोक्षराय नमः। ओं नारसिंहाय नमः। ओं अच्युताय नमः। ओं जनार्दनाय नमः। ओं उपेन्द्राय नमः। ओं श्रीकृष्णाय नमः। ॐ वेङ्कटेशाय नमः। नमः। ओं विरूपाक्षाय नमः। ओं विश्वेशाय नमः। ओं विश्वभावनाय नमः। ओं विश्वसटाय नमः। ओं विश्वसम्मत्रे नमः। ओं विश्वप्राणाय नमः। ओं विराड्वपुषाय नमः। ओं शेषाद्रिनिलताय नमः। ओं अशेषभक्त दुःखप्रणाशनाय नमः। ओं शेषस्तुत्याय नमः। ओं शेषसायिने नमः। ओं विशेषज्ञाय नमः। ओं विभवे नमः। ओं स्वभुवे नमः। ओं इष्टवे नमः। ओं जिष्टवे नमः। ओं वर्तिष्ठवे नमः। ओं उत्सहिष्टवे नमः। ओं सहिष्टुकार नमः। ओं राजिष्टवे नमः। ओं ग्रसिष्टवे नमः। ओं वर्तिष्ठवे नमः। ओं वरिष्ठुकार नमः। ओं कालरन्ध्राय नमः। ओं कालगोत्रे नमः। ओं कालाय नमः। शम्भवे नमः। ओं स्वयंभुवे नमः। ओं अम्बोजनाभरे नमः। ओं स्तम्भितवारितरे नमः। ओं अम्बोधिनन्दिनीचाररे नमः। ओं शोणाम्बरपरपरवाय नमः। ओं कम्बुग्रीवाय नमः। ओं शम्भरारिरूपाय नमः। ओं सम्भर नमः। ओं गुणप्रियाय नमः। ओं दुर्गुणध्वंसकृताय नमः। ओं सर्वसुगुणाय नमः। ओं गुणाभासकाय नमः। ओं परेशाय नमः। ओं परमात्मने नमः। ओं परस्मै ज्योतिषे नमः। ओं पराजेगतटे नमः। ओं परस्मै पताय नमः। ओं यद्वाससे नमः। ओं पारम्पर्यशुभप्रदाय नमः। ओं ब्रह्माण्डगर्भाय नमः। ओं ब्रह्मण्याय नमः। ओं ब्रह्मसिजाय नमः। ओं ब्रह्मबोधिताय नमः। ओं ब्रह्मस्तुत्याय नमः। ओं ब्रह्मवादिने नमः। ओं ब्रह्मचर्यपरायणाय नमः। ओं सत्यव्रतार्थसन्तुष्टाय नमः। ओं सत्यरूपिणे नमः। ओं झषाङ्गवदाय नमः। ओं सोमकप्राणकारिणे नमः। ओं अनिताम्नाराय नमः। ओं अब्धिसञ्चराय नमः। ओं देवासुरवरस्तुत्याय नमः। ओं पदन्वन्तरधारकाय नमः। ओं धन्वन्तररे नमः। ओं कच्छपाङ्गाय नमः। ओं पयोनिधिविमन्तकाय नमः। ओं अमरामृतसन्दात्रे नमः। ओं धृतसम्मोहने भपुषे नमः। ओं रमोहकमाजाविरे नमः। ओं रक्षसन्दोहभञ्जनाय नमः। ओं हिरण्याक्षविदारिणे नमः। ओं यज्ञाय नमः। ओं यज्ञविभावनाय नमः। ओं यज्ञयोर्विसमुद्धर्त्रे नमः। ओं लीलाकरणाय नमः। ओं प्रतापवते नमः। ओं दण्डकासुरविध्वंसनाय नमः। ओं वक्रसंस्थाय नमः। ओं क्षमाधराय नमः। ओं गन्धर्वशापकरणाय नमः। ओं पुण्यगन्धाय नमः। ओं विचक्षणाय नमः। ओं कराळवक्त्राय नमः। ओं सोमार्कनेत्राय नमः। ओम षड्गुणवैभवाय नमः। ओम श्वेतकोटनाय नमः। ओम गोत्रितब्रुवे नमः। ओम गुर्गुरध्वनिविभ्रमाय नमः। ओम द्रागीयसाय नमः। ओम नीलकेसराय नमः। ओम जाग्रदम्बुजलोचनाय नमः। ओम घृणावते नमः। ओम घृणिसंमोहाय नमः। ओम महाकालाग्निदीपिताय नमः। ओम ज्वालाकरालवदनाय नमः। ओम महोल्काकुलवीक्षणाय नमः। ओम शटानिर्भिन्नमेकौकाय नमः। ओम दंस्तार्व्याप्तदिक्तनाय नमः। ओम उच्छ्वासाकृष्टभूतसाय नमः। ओम निष्पासत्यक्तविश्वसनाय नमः। ओम अन्तर्ब्रह्मजगद्गर्भाय नमः। ओम अनन्ताय नमः। ओम ब्रह्मकपालकृताय नमः। ओम उग्राय नमः। ओम वीराय नमः। ओम महाविष्णवाय नमः। ओम ज्वलनाय नमः। ओम सर्वतोमुखाय नमः। ओम नृसिंहाय नमः। ओम भीषणाय नमः। ओम भद्राय नमः। ओम मृत्यवे नमः। ओम सनातनाय नमः। ओम सभास्तम्भोद्भवाय नमः। ओम भीमाय नमः। ओम शिरोमालिने नमः। ओम महेश्वराय नमः। ओम द्वादशादित्यचूडालाय नमः। ओम कल्पधूमसदाचवदाय नमः। ओम हिरण्यकोरस्थलभिन्नकाय नमः। ओम सिंहमुखाय नमः। ओम अनघाय नमः। ओम प्रह्लादवरदाय नमः। ओम धीमताय नमः। ओम भक्तसङ्गप्रतिष्ठिताय नमः। ओम ब्रह्मरुद्रादिसंसेव्याय नमः। ओम सिद्धसाध्यप्रभुचिराय नमः। ओम लक्ष्मीनृसिंहाय नमः। ओम देवेशाय नमः। ओम ज्वालाजिह्वान्द्रमालिकाय नमः। खड्गिने नमः। ओम खेटिने नमः। ओम महेश्वासनाय नमः। ओम कपालिनाय नमः। ओम मुसलिनाय नमः। ओम हारिणाय नमः। ओम पासिनाय नमः। ओम सूर्यनाय नमः। ओम महाभागवे नमः। ओम ज्वरग्नाय नमः। ओम रोगलुण्टकाय नमः। मौञ्जीटाय नमः। ओम छात्रकाय नमः। ओम दण्डिनाय नमः। ओम कृष्णादिनधराय नमः। ओम मतवे नमः। ओम अतीतभेदाय नमः। ओम वेदान्तोद्धारकाय नमः। ओम सामवेद्याय नमः। ओम बलिभेस्पप्रतिष्ठिताय नमः। ओम परीक्षाळितपादाब्जाय नमः। ओम विन्द्यावलिविमानताय नमः। ओम त्रिपादभूमिस्वीकर्त्राय नमः। ओम विश्वरूपप्रदर्शकाय नमः। ओम धृतत्रिविक्रमाय नमः। ओम स्वाङ्गिरिनखभिन्नाण्डकर्पणाय नमः। ओम पज्जातवागिनीदाय पवित्रिताय जगत्राय नमः। ओम इति सम्मानिताय नमः। ओम पुण्याय नमः। ओम दैत्यरोर्द्राय नमः। ओम जरोर्द्राय नमः। ओम सुरराज्यप्रदाय नमः। शुक्रपदकृताय नमः। ओम सुगरीश्वराय नमः। ओम जामरज्ञाय नमः। ओम कुटारिणाय नमः। ओम कार्तवीर्यविदारणाय नमः। ओम रेणुकादासिरोहारिणाय नमः। ओम दुष्टक्षत्रियमर्दनाय नमः। ओम वर्चस्विनाय नमः। ओम दानशीलाय नमः। ओम धनुष्पदाय नमः। ओम ब्रह्मवित्तमाय नमः। ओम अत्युदग्राय नमः। ओम समग्राय नमः। ओम न्यग्रोधाय नमः। ओम दुष्टनिग्रहाय नमः। ओम रविवंशसमुद्भूताय नमः। ओम राघवाय नमः। ओम भरताग्रजाय नमः। ओम कौसल्याधनदाय नमः। ओम रामाय नमः। ओम विश्वामित्रप्रियङ्कराय नमः। ओम ताटकारदाय नमः। ओम सुबाहुघ्नाय नमः। ओम बलातिबलमन्त्रपदाय नमः। ओम अहल्याशापविच्छेदनाय नमः। ओम प्रविष्टधनकालदाय नमः। ओम स्वयं वरसभासंस्थाय नमः। ओम ईशतापप्रभजनाय नमः। ओम जानकीपरनेत्राय नमः। ओम जनकादिशसंस्तुताय नमः। ओम जमदग्निधनुधातरोद्राय नमः। ओम अयोध्यारिवाग्रण्याय नमः। ओम पितृवाक्यप्रतिफलाय नमः। ओम त्यक्तराज्याय नमः। ओम सलक्ष्मणाय नमः। ओम ससीताय नमः। ओम चित्रकूटस्थाय नमः। ओम वरदाहितराज्यकाय नमः। ओम काकदर्पप्रार्थनाय नमः। ओम दण्डकारण्यवासकाय नमः। पञ्चवटीविकारणाय नमः। ओम स्वधर्मपरिकोषकाय नमः। ओम विराधग्नाय नमः। ओम अगस्त्यमुख्यमुनिसंमानिताय नमः। ओम पुंसे नमः। ओम इन्द्रजापतराय नमः। ओम खड्गधराय नमः। ओम अक्षयसारकाय नमः। ओम खरान्तकाय नमः। ओम दूषणाय नमः। त्रिशिरस्करभवे नमः। ओम वृषाय नमः। ओम शूर्पणखानासाच्छेद्राय नमः। ओम वल्कलधारकाय नमः। ओम जटावताय नमः। ओम पटशालास्थाय नमः। ओम आरीचबलमर्दकाय नमः। ओम पक्षिराट्कृतसंवाराय नमः। ओम रवितेजसाय नमः। ओम महाबलाय नमः। ओम शबर्यानीतबलभुजाय नमः। ओम हनुमत्परितोषितार नमः ओम सुग्रीवाभरदार नमः ओम दैत्यकावक्षेपणवासुरार नमः ओम सप्तसार समुच्चत्र नमः ओम वालिकृते नमः ओम कपिसंवृतार नमः ओम वायुसूरकृता सेवार नमः ओम त्यक्तपम्पार नमः ओम कुशासनाय नमः ओम भुदन्वतीरकार नमः ओम सुरार नमः ओम विभीषणवरप्रदार नमः ओम शैतकृताय नमः ओम दैत्यग्रे नमः ओम प्राप्तालङ्कार नमः ओम अलङ्कारपताय नमः ओम अधिकारसरश्चत्र नमः ओम कुम्भकर्णविभेदनाय नमः ओम दशकण्ठशिरोध्वंसनाय नमः ओम जाम्बवत्प्रमुखावृताय नमः ओम जानकीसाय नमः ओम सुराध्यक्षाय नमः ओम साकेतसाय नमः ओम पुण्यश्लोकाय नमः ओम वेदवेद्याय नमः ओम स्वामितीर्थनिवासकाय नमः ओम लक्ष्मीसरकेललोलाय नमः ओम लक्ष्मीसाय नमः ओम लोकरक्षकाय नमः ओम देवकी गर्भसम्भूताय नमः ओम यशोदेक्षणलारिताय नमः वसुदेवकृतस्तोत्राय नमः ओम नन्दगोपमनोहराय नमः नमः ओम गदापतये नमः ओम नीलकुन्तलाय नमः पूतनाप्राणसंमत्राय नमः ओम तृणावर्तविनाशनाय नमः ओम गर्गारोपितनामाङ्काय नमः ओम वासुदेवाय नमः ओम अदोक्षराय नमः ओम गोपिकास्तन्यपादाय नमः ओम बलभद्रारुडाय नमः ओम अच्युताय नमः ओम वैयाघ्रनगभूषाय नमः वत्सजटाय नमः ओम वत्सभर्धराय नमः ओम क्षीरसाराय नमः ओम दधिभाण्डप्रमर्दनाय नमः नवनीतापात्राय नमः ओम नीलनीलसभासुराय नमः ओम आबीरतुष्टदौर्जन्याय नमः नीलपद्मनिपालनाय नमः ओम मातृदर्शनविश्वास्याय नमः उलूकलनिबन्धनाय नमः नळकूपरसापान्ताय नमः ओम गोधूलीचुरिताङ्गाय नमः ओम गोसङ्गरक्षकाय नमः ओम श्रीसाय नमः ओम बृन्दारण्यनिवासकाय नमः ओम वत्सान्तकाय नमः ओम भगद्वेषणे नमः ओम दैत्याम्बरमारलाय नमः ओम महाजगरचण्डाग्रणे नमः ओम सकटप्राणकण्टकाय नमः ओम इन्द्रसेव्याय नमः ओम पुण्यगात्राय नमः ओम करचिताय नमः ओम चण्डदितिताय नमः ओम तालपक्वबलासनाय नमः ओम काळीयपडिदर्पघ्नाय नमः ओम नागपत्रे स्तुतिप्रीताय नमः ओम प्रलम्बासुरखण्डनाय नमः ओम दावाग्निबलसंहारिणाय नमः ओम बलहारिणाय नमः ओम गदाग्रधाय नमः ओम गोपाङ्गनाचेलचोराय नमः ओम पाहतो लीलाविशारदाय नमः ओम वंशकारप्रवीणाय नमः ओम गोपयस्ताम्बुजार्चिताय नमः ओम मुनिपत्याहृताहाराय नमः ओम मुनिश्रेष्ठाय नमः ओम मुनिप्रियाय नमः ओम गोवर्धनाद्रि सन्दर्द्राय नमः ओम शङ्करन्दरतमोपकाय नमः सदुद्यानभिलाषाय नमः ओम रासक्रीडापरायणाय नमः वरुणाभ्यर्चिताय नमः ओम गोपीप्रार्थिताय नमः पुरुषोत्तमाय नमः ओम अक्रूरस्फुरिसम्प्रीताय नमः ओम कुब्जारवरधारकाय नमः ओम मुष्टिकारप्रहारिणाय नमः चाणूरोधरधारणाय नमः ओम मल्लयुद्धाग्रगण्याय नमः ओम पितृबन्धनमोचकाय नमः ओम अत्तमातङ्ग पञ्चास्याय नमः ओम कंसग्रीवानिक्रन्दनाय नमः ओम उग्रसेनप्रतिष्ठाद्राय नमः ओम रत्नसिंहासनस्थिताय नमः ओम कालनेमगलद्वेषणाय नमः ओम मुचुकुन्दवरप्रधाय नमः साल्वसेवित दुर्दर्शय राजस्पै निवारणाय नमः ओम रुक्मिगर्वापारिणे नमः ओम रुक्मिणी नयनोत्सवाय नमः ओम प्रद्युम्न जनकाय नमः ओम कामिने नमः ओम प्रद्युम्न नमः ओम द्वारकाधिपाय नमः ओम अन्यात्रे नमः ओम महामाताय नमः ओम जाम्बवत्कृतसङ्गराय नमः ओम जाम्बूनदां भरधराय नमः ओम गम्याय नमः ओम जाम्बवती विभवे नमः ओम कालिन्दी प्रतितारामकेळराय नमः ओम कुञ्जावतंसकाय नमः ओम मन्दारसुमनोभास्पदे नमः ओम सचीताभीष्टरारकाय नमः। ओम सत्यराजन्मानसोल्लासनाय नमः ओम सत्याधारणाय नमः ओम शुभाभगाय नमः ओम शततन्मकराय नमः ओम सिद्धाय नमः ओम पाण्डवप्रियकोत्सवाय नमः ओम भद्रप्रियाय नमः ओम सुभद्राय भ्रात्राय नमः ओम नग्नतिदेवी भवाय नमः ओम किरीटकुण्डलधराय नमः ओम कल्पपल्लवलालिताय नमः ओम वैष्पे प्रलयपाशावताय नमः ओम मित्रविन्दारिपाय नमः ओम अभयाय नमः ओम स्वमूर्तिकेळ सम्प्रीताय नमः ओम लक्ष्मणोद्धारमानसाय नमः ओम प्राज्योतिषारिपध्वंसनाय नमः ओम तत्सैन्यान्तकराय नमः ओम अमृताय नमः ओम भूरिस्तुताय नमः ओम भूरिभोगाय नमः ओम भूषणाम्बरसंयुताय नमः ओम बहुरामाकृताक्लादाय नमः ओम गन्धमाल्याललेपनाय नमः ओम नारदाधृतचरिताय नमः ओम देवेशाय नमः ओम विस्पराजाय नमः ओम गुरवे नमः ओम बाणभागविताराय नमः ओम तापज्वरविनाशकाय नमः ओम शोद्धरक्षेत्रे नमः ओम व्यक्ताय नमः ओम शिववाक्तुष्टमानसाय नमः ओम महेशज्वरसंस्तुत्याय नमः ओम सीतज्वरवरान्तकाय नमः ओम दिगराजोद्धारकाय नमः ओम पौण्ड्रकाधिपतोद्यराय नमः ओम विविचारचलोद्विग्रह ब्राह्मणेषु ध्वजाभराय नमः ओम जरासन्धबलद्वेषिणे नमः ओम केशीदैत्यभयङ्कराय नमः ओम चक्रिणे नमः ओम चैध्यान्तकाय नमः ओम सभ्याय नमः ओम राजबन्धविमोचकाय नमः ओम राजसूयकविर्भोक्त्रे नमः ओम स्निग्धाङ्गाय नमः शुभलक्षणाय नमः ओम दानावक्षणसम्प्रीताय नमः ओम कुचेलाभीष्टरारकाय नमः ओम सत्त्वादिगुणगम्भीराय नमः ओम द्रौपदी बाणरक्षकाय नमः ओम भीष्मद्याय नमः ओम भक्तभस्ताय नमः ओम भीमपूज्याय नमः ओम दयानिधराय नमः ओम दन्तवक्त्रशिरस्त्राय नमः ओम कृष्णाय नमः ओम कृष्णासकाय नमः ओम स्वराजाय नमः ओम वैद्यगन्ते प्रमोदराय नमः ओम बर्हि बर्ह विभूषणाय नमः ओम पार्थ कौरव सन्धानकारिणे नमः ओम दुःशासनान्तकारिणे नमः ओम बुद्धाय नमः ओम विशुद्धाय नमः ओम सर्वज्ञाय नमः ओम कृतिहिंसा विनन्दकाय नमः ओम त्रिपुरस्त्रीमानभङ्गाय नमः ओम सर्वशास्त्रविशारदाय नमः ओम निर्विकाराय नमः ओम निर्ममाय नमः ओम निराभासाय नमः ओम निरामयाय नमः ओम जगन्मोकधर्मिणे नमः ओम दिग्वस्त्राय नमः ओम दिक्पदेश्वराय नमः ओम कल्गिराय नमः ओम लेचप्रात्राय नमः ओम दुष्टनिग्रहकारकाय नमः ओम धर्मप्रतिष्ठाकारिणे नमः ओम चातुर्वर्ण्यविभागकृताय नमः ओम युगान्तकाय नमः ओम युगाकरान्ताय नमः ओम युगकृताय नमः ओम युगभासकाय नमः ओम कामाराय नमः ओम कामकारिणे नमः ओम निष्कामाय नमः ओम कामितार्थराय नमः ओम सवितुर्वरेण्याय भर्गसाय नमः ओम साग्निणे नमः ओम वैकुण्ठमन्दिराय नमः ओम हयग्रीवाय नमः ओम कैटभाराय नमः ओम ग्राहग्नाय नमः ओम गजरक्षकाय नमः ओम सर्वसंशयविचेत्राय नमः ओम सर्वभक्तसमुत्सुकाय नमः ओम कपर्दिने नमः ओम कामकारिणे नमः ओम कलाय नमः ओम काष्ठाय नमः ओम स्मृताय नमः ओम धृताय नमः ओम अनाथाय नमः ओम अप्रमेयौजसाय नमः ओम प्रदानाय नमः ओम सनिरूपकाय नमः निर्लेपाय नमः ओम निस्पृहाय नमः ओम असङ्काय नमः ओम निर्भराय नमः नीतिपारकाय नमः ओम निष्प्रेष्याय नमः ओम निष्क्रियाय नमः ओम शान्ताय नमः ओम निष्प्रपञ्चाय नमः ओम निधाय नमः ओम नराय नमः ओम कर्मिणे नमः ओम अकर्मिणे नमः ओम विकर्मिणे नमः ओम कर्मेप्सवे नमः ओम कर्म भावनाय नमः ओम कर्माङ्गाय नमः ओम गर्भविन्यासाय नमः ओम महाकर्मिणे नमः ओम महाव्रतिने नमः ओम गर्भभुजाय नमः ओम कर्मफलदाय नमः ओम कर्मेशाय नमः ओम कर्मनिग्रहाय नमः ओम नराय नमः ओम नारायणाय नमः ओम दामताय नमः ओम कपिलाय नमः ओम कामदाय नमः ओम सुचाय नमः ओम तप्त्राय नमः ओम जप्त्राय नमः ओम अक्षमालावताय नमः ओम गन्ध्राय नमः ओम नेत्राय नमः ओम लटाय नमः ओम गताय नमः ओम शिष्टाय नमः ओम द्रष्टाय नमः ओम रिपुद्वेष्टाय नमः ओम रोष्टाय नमः ओम वेष्टाय नमः। ओम महानटाय नमः ओम रौद्राय नमः ओम पौद्राय नमः ओम महारोद्राय नमः ओम श्रद्धावताय नमः ओम सत्यधिये नमः ओम सुभाष नमः ओम मन्त्रिणे नमः ओम मन्त्राय नमः ओम मन्त्रगम्याय नमः ओम मन्त्रहृदय नमः ओम परमन्त्रहृदय नमः ओम मन्त्रभृतय नमः ओम मन्त्रपरधाय नमः ओम मन्त्रेशाय नमः ओम मन्त्रविग्रहाय नमः मन्त्राङ्गाय नमः ओम मन्त्रविन्यासाय नमः ओम महामन्त्राय नमः ओम महाक्रमाय नमः ओम स्थिरधिये नमः ओम स्थिरविज्ञानाय नमः ओम स्थिरप्रज्ञाय नमः ओम स्थिरासनाय नमः ओम स्थिरयोगाय नमः ओम स्थिराधाराय नमः ओम स्थिरमार्गाय नमः ओम स्थिरागमाय नमः ओम निःश्रेयसाय नमः ओम निरीहाय नमः ओम अग्नये नमः ओम निरवध्याय नमः ओम निरञ्जनाय नमः ओम निर्वैराय नमः ओम निरहंकाराय नमः ओम निर्दम्भाय नमः ओम निरसूरकाय नमः ओम अनंताय नमः ओम अनंत बाहुरवे नमः ओम अनंतांगरवे नमः ओम अनंतादृशे नमः ओम अनंत भक्तराय नमः ओम अनंतांगाय नमः अनंतरूपाय नमः ओम अनंतकृताय नमः ओम ऊर्ध्वरदासाय नमः ओम ऊर्ध्वलंकाय नमः ओम ऊर्ध्वमूर्धने नमः ओम ऊर्ध्वशाखकाय नमः ओम ऊर्ध्वाय नमः ओम ऊर्ध्वाधरक्षिणे नमः ऊर्ध्वज्वालाय नमः ओम निराकुलाय नमः ओम वीराय नमः ओम बीजप्रदाय नमः ओम नित्याय नमः ओम निधाराय नमः ओम निष्कृताय नमः ओम कृतिनाय नमः ओम महताय नमः ओम अणियसाय नमः ओम गरमणाय नमः ओम सुषमाय नमः ओम चित्रमालिकाय नमः ओम नभस्पृशाय नमः ओम नभसोज्योतिषे नमः ओम नभस्पते नमः ओम निन्नभसे नमः ओम नभसे नमः ओम भवे नमः ओम विभवे नमः प्रभवे नमः ओम संभवे नमः ओम अहियसे नमः ओम पूर्भवाकृतये नमः ओम महानन्दाय नमः ओम असुराय नमः ओम होरासे नमः ओम महोत्सवाय नमः ओम महाक्रोधाय नमः ओम महाज्वालाय नमः ओम महाशान्ताय नमः ओम महागुणाय नमः ओम सत्यव्रताय नमः ओम सत्यपराय नमः ओम सत्यसन्धाय नमः ओम सदाङ्गराय नमः ओम सत्यसाय नमः ओम सत्यसङ्कल्पाय नमः ओम सत्यचारित्रलक्षणाय नमः ओम अन्तश्चराय नमः ओम अन्तरात्मने नमः ओम परमात्मने नमः ओम चिदात्मकाय नमः ओम रोचनाय नमः ओम रोचमानाय नमः ओम साक्षिणाय नमः ओम सौराय नमः ओम जनार्दनाय नमः ओम मुकुन्दाय नमः ओम नन्दनिष्पन्दाय नमः ओम स्वर्णभिन्दवे नमः ओम पुरन्दराय नमः ओम अरिन्दमाय नमः ओम सुमन्दाय नमः ओम कुन्दमन्दारहासवताय नमः ओम चन्दनारूढाय छन्दाङ्गाय नमः ओम आनन्दिनाय नमः ओम नन्दनन्दनाय नमः ओम अनसूयानन्दनाय नमः ओम अत्रिनेत्रानन्दाय नमः ओम सुनन्दवताय नमः ओम शङ्कवताय नमः ओम पङ्कजकराय नमः ओम कुङ्कुमाङ्गाय नमः ओम जयाङ्कुशाय नमः ओम अम्बोजमकरन्दाढ्याय नमः ओम निष्पङ्काय नमः ओम अगरुपङ्किलाय नमः ओम इन्द्राय नमः ओम चन्द्ररताय नमः ओम चन्द्राय नमः ओम अतिचन्द्राय नमः ओम चन्द्रभासकाय नमः ओम उपेन्द्राय नमः ओम इन्द्रराजाय नमः ओम वागेन्द्राय नमः ओम चन्द्रलोचनाय नमः ओम प्रतीचे नमः ओम पराचय नमः ओम परस्मै धाम्ने नमः ओम परमार्थाय नमः ओम परात्तराय नमः ओम अपारवाचाय नमः ओम पारगामिने नमः ओम पारावराय नमः ओम परावराय नमः ओम सहस्पराय नमः ओम अर्थदात्राय नमः ओम सहनाय नमः ओम साहसने नमः ओम जीने नमः ओम तेजस्वराय नमः ओम वायुविशिखिने नमः ओम तपस्वराय नमः ओम तपसोत्तमाय नमः ओम ऐश्वर्योद्भूतकृते नमः ओम भूतराय नमः ऐश्वर्याङ्गकलाबोधाय नमः ओम अम्बोधिसाटिने नमः ओम भगवते नमः ओम सर्वज्ञाय नमः ओम सामपारकाय नमः ओम महायोगिने नमः ओम महाधीराय नमः महाभोगिने नमः ओम महाप्रभवे नमः ओम महावीराय नमः ओम महातुष्टरे नमः ओम महापुष्टरे नमः ओम महागुणाय नमः ओम महादेवाय नमः ओम महाभगवे नमः ओम महाधर्माय नमः ओम महेश्वराय नमः। ओम समीपकाय नमः ओम दूरगामिने नमः ओम स्वर्गमार्गनिरगलाय नमः ओम नगाय नमः ओम नगधराय नमः ओम नागाय नमः ओम नागेशाय नमः ओम नागपालकाय नमः ओम हिरण्मदाय नमः ओम स्वर्णरेतसे नमः ओम हिरण्याक्षिषे नमः ओम हिरण्यदाय नमः ओम गुणगण्याय नमः ओम शरण्याय नमः ओम पुण्यकीर्तने नमः ओम पुराणकाय नमः ओम जन्यभृताय नमः ओम जन्यसन्नद्धाय नमः ओम दिव्यपञ्चायूताय नमः ओम वसिताय नमः ओम दौर्जन्यभङ्गाय नमः ओम पर्जन्याय नमः ओम सौजन्यनिलयाय नमः ओम अलयाय नमः ओम जलान्तरान्तकाय नमः ओम भस्मदैत्यनाशनाय नमः ओम आमनसाय नमः ओम श्रेष्ठाय नमः ओम सर्विष्ठाय नमः ओम द्रागिष्ठाय नमः ओम गरिष्ठाय नमः ओम गरुडध्वजाय नमः ओम ज्येष्ठाय नमः ओम दडिष्ठाय नमः ओम वरिष्ठाय नमः ओम द्रागीयसाय नमः ओम प्रणवाय नमः ओम फणिने नमः ओम सम्प्रदायकराय नमः ओम स्वामिने नमः ओम सुरेशाय नमः ओम माधवाय नमः ओम माधवे नमः ओम निर्निमेषाय नमः ओम विरते नमः ओम वेदसे नमः ओम बलवते नमः ओम जीवनाय नमः ओम बलिने नमः ओम स्मत्रे नमः ओम श्रोत्रे नमः ओम विगत्रे नमः ओम ध्यात्रे नमः ओम नेत्रे नमः ओम समाज नमः ओम असमाज नमः ओम होत्रे नमः ओम पोत्रे नमः ओम महाभक्त्रे नमः ओम रत्रे नमः ओम मन्त्रे नमः ओम कलान्तकाय नमः ओम दात्रे नमः ओम ग्राहहित्रे नमः ओम मात्रे नमः ओम नियन्त्रे नमः ओम अनन्तवैभवाय नमः ओम गोत्रे नमः ओम गोपयित्रे नमः ओम मन्त्रे नमः ओम धर्मजागरित्रे नमः ओम धवाय नमः ओम गत्रे नमः ओम क्षेत्रगदाय नमः ओम क्षेत्रप्रदाय नमः ओम क्षेत्रज्ञाय नमः ओम आत्मविने नमः ओम क्षेत्रिणे नमः ओम क्षेत्रकराय नमः ओम क्षेत्रप्रियाय नमः ओम क्षेमकराय नमः ओम मरुते नमः ओम भक्तिप्रदाय नमः ओम मुक्तिदाय नमः ओम शक्तिदाय नमः ओम युक्तिदायकाय नमः ओम शक्तिदाय नमः ओम मुक्तियसरक्षणे नमः ओम सूक्तरे नमः ओम आम्नाय सूक्तिकाय नमः ओम धनञ्जयाय नमः ओम धनाध्यक्षाय नमः ओम धनिकाय नमः ओम धनदाधिपाय नमः ओम महाधनाय नमः ओम महामानिने नमः ओम दुर्योधनविमानिताय नमः ओम रत्नाकराय नमः ओम रत्नरोषजाय नमः ओम रत्नगर्भाष्टजाय नमः ओम सूचाय नमः ओम रत्नसारिजाय नमः ओम मौलिरत्नभासाय नमः ओम रत्नकङ्कणाय नमः ओम अन्तर्लक्ष्याय नमः ओम अन्तरभ्यासनाय नमः ओम अन्तर्ध्यानाय नमः ओम जितासनाय नमः ओम अन्तरङ्गाय नमः ओम दयापदाय नमः ओम अन्तर्माजाय नमः ओम महान्नवाय नमः ओम सरसाय नमः ओम सिद्धरसिकाय नमः ओम सिद्धाय नमः ओम साध्याय नमः ओम सदागताय नमः ओम आयुप्रदाय नमः ओम आयुष्पदाय नमः ओम अर्चिष्पदाय नमः ओम ओषधीपदाय नमः ओम अष्टश्रीये नमः ओम अष्टभागाय नमः ओम अष्टककुव्याप्त यशसाय नमः ओम रतिनाय नमः ओम अष्टापराय नमः ओम सुवर्णाभाय नमः ओम अष्टमूर्तये नमः ओम त्रिमूर्तिमदाय नमः ओम अस्वप्नाय नमः ओम स्वप्नगाय नमः ओम स्वप्नाय नमः ओम सुस्वप्नफलधारकाय नमः ओम दुःस्वप्नध्वंसकाय नमः ओम दस्तनिर्निमित्ताय नमः ओम शिवङ्कराय नमः ओम सुवर्णवर्णाय नमः ओम सम्भाव्याय नमः ओम अन्निताय नमः ओम अन्नसमुखाय नमः ओम सुवर्णमुखरीतिरशिवध्यात पराम्बुदाय नमः ओम दाक्षायणी भचस्तुष्टाय नमः ओम दुर्वासो दृष्टिगोचराय नमः ओम अम्बरीषव्रतप्रीताय नमः ओम महाकृतिविभञ्जनाय नमः ओम आभिचारकध्वंसनाय नमः ओम कालसर्पभयान्तकाय नमः ओम सुदर्शनाय नमः ओम कालमेघश्यामाय नमः श्रीमन्त्रभाविताय नमः ओम हेमाम्बुजसरस्राय नमः ओम श्रीमनोभाविताय नमः श्रीप्रदत्ताम्बुजसगुणाय नमः ओम श्रीकेळराय नमः ओम श्रीनिधराय नमः ओम भवाय नमः ओम श्रीप्रदाय नमः ओम वामनाय नमः ओम लक्ष्मीनारकाय नमः ओम चतुर्भुजाय नमः ओम संतृप्ताय नमः ओम तर्पिताय नमः ओम तीर्थस्वातृसौख्यप्रदर्शकाय नमः। ओम अगस्त्य सूर्यमत्राय नमः। ओम दर्शिता व्यक्तभावनाय नमः। कपिलार्चिताय नमः। ओम कपिलवताय नमः। सुस्नाताकविपाटनाय नमः। ओम ऋषाकवताय नमः। ओम कपिस्वामी मनोन्तस्तरविग्रहाय नमः। ओम मन्निप्रियाय नमः। ओम अर्थसम्भाव्याय नमः। ओम जनलोकविदारकाय नमः। ओम मन्निप्रभाय नमः। ओम मन्नितेजसे नमः। ओम शुभाभीष्टप्रदाय नमः। ओम यमिने नमः। ओम वरुणक्षेत्रनिलजाय नमः। ओम अरुणाय नमः। ओम वारणार्चिताय नमः। वायुस्थानकृताभासाय नमः। ओम वायुगाय नमः। ओम वायुसंवृताय नमः। ओम यमान्तकाय नमः। अभिजननाय नमः। ओम यमलोकनिवारणाय नमः। ओम यमिनामकरगण्याय नमः। ओम संयमिने नमः। ओम यमभाविताय नमः। ओम इन्द्रोध्यानसमीपस्थाय नमः। ओम इन्द्रदिग्विजटाय नमः। ओम प्रभवे नमः। ओम यक्षराक्षरसीवासाय नमः। ओम अक्षयरितिकोसकृताय नमः। ओम स्वामितीर्थकृतावासाय नमः। ओम स्वामिध्येनाय नमः। ओम अदोक्षराय नमः। ओम वरागाध्यष्ट तीर्थाभिसेविताङ्घ्रिसरोरगाय नमः। ओम पाण्डुतीर्थाभिषिक्ताङ्गाय नमः। युधिष्ठिरवरप्रदाय नमः। ओम भीमान्तकरणारूढाय नमः। ओम श्वेतवाहनसख्यवराय नमः। ओम नकुलाभरदाय नमः। ओम माद्रीसहदेवाभिवन्दिताय नमः। ओम कृष्णासापदसन्दात्राय नमः। ओम कुन्तेस्तुतिरताय नमः। ओम दमिनाय नमः। ओम नारदादिमुनिस्तुत्याय नमः। ओम नित्यकर्मपरायणाय नमः। ओम दर्शिता व्यक्तरूपाय नमः। ओम वीणानादप्रमोदिताय नमः। ओम षट्कोटितीर्थचर्यावताय नमः। ओम देवतीर्थकृताष्टमाय नमः। ओम बिल्वामलजलस्नाय नमः। ओम सरस्वत्यम्बुसेविताय नमः। ओम तुम्बुरोदक संस्पर्श जनचित्तरमोपकाय नमः। ओम मत्स्यवामनकूर्माभितीर्थराजाय नमः। ओम पुराणमृताय नमः। ओम चक्रध्येयपराम्बुदाय नमः। शङ्खपूजितपादुकाय नमः। ओम रामतीर्थविहारिणे नमः। ओम बलभद्रप्रतिष्ठिताय नमः। ओम जामरज्ञसरस्तीर्थजलसचरतपिताय नमः। ओम पापापहारिकीलाल सुस्नारागविनाशनाय नमः। ओम नभो गङ्गाभिषिक्ताय नमः। ओम नागतीर्थाभिषेकपताय नमः। ओम कुमारधारातीर्थस्थाय नमः। ओम वटुवेशाय नमः। सुवेखलाय नमः। ओम वृद्धस्य सुकुमारत्वप्रदाय नमः। ओम सौन्दर्यवताय नमः। ओम सुखिनाय नमः। ओम प्रियंवराय नमः। ओम कुक्षराय नमः। ओम इक्ष्वाकुकुलनन्दनाय नमः। ओम नीलकोक्षीरधाराभुवे नमः। ओम वराहाचरणारकाय नमः। ओम भरद्वारप्रतिष्ठावताय नमः। ओम बृहस्पतिविभाविताय नमः। ओम अञ्जनाकृतपूजावताय नमः। ओम अञ्जनेकरार्चिताय नमः। ओम अञ्जनाद्रिनिवासाय नमः। ओम मुञ्जकेशाय नमः। ओम पुरन्दराय नमः। किन्नरद्वयसम्बन्धिवन्दमोक्षप्रदारकाय नमः। ओम वैकारसमकारम्भाय नमः। ओम ऋषज्ञानाय नमः। ओम ऋषाचलाय नमः। ओम ऋषकारप्रभेत्राय नमः। ओम क्रीडनाचारसम्भ्रमाय नमः। ओम संवत्सलेय विन्यस्तराध्याय नमः। ओम नारायणप्रियाय नमः। ओम दुर्मेधभञ्जकाय नमः। ओम प्राज्ञाय नमः। ओम ब्रह्मोत्सवमोत्सुकाय नमः। ओम भद्रासुरशिरश्चेतृणे नमः। ओम भद्रक्षेत्रिणे नमः। ओम सुभद्रपताय नमः। ओम मृगजाक्षीणसन्नाहाय नमः। ओम शङ्कराजन्यतुष्टिताय नमः। ओम स्थानस्थाय नमः। ओम वैनतेराङ्गभाविताय नमः। ओम अशरीरवताय नमः। ओम भोगेन्द्रभोग संस्थानाय नमः। ओम ब्रह्मादिगणसेविताय नमः। ओम सहस्रार्कचताभास्पद्विमानान्तस्थिताय नमः। ओम गुणिनाय नमः। ओम विष्पक्सेनकृतस्तोत्राय नमः। ओम सनन्दरपरिव्रताय नमः। ओम जाह्नव्याधिरधिसेव्याय नमः। ओम सुरेशाद्यभिवन्दिताय नमः। ओम सुराङ्गनानृत्यपराय नमः। ओम गन्धर्वो ओम राकेन्दुसङ्कासनकाय नमः। ओम कोमलाङ्घ्रिसरोरगाय नमः। ओम कच्छपप्रवताय नमः। ओम कुन्दगुल्पगाय नमः। ओम स्वच्छकूर्पराय नमः। ओम मेदुरस्पन्नवस्त्राढ्यघटितसस्त मेघलाय नमः। ओम प्रोल्लसचुरिकाभास्पत्कटितेशाय नमः। ओम शुभङ्कराय नमः। ओम अनन्तपद्मरस्ताननाभराय नमः। ओम मौक्तिकमालिकाय नमः। ओम मन्दारचाम्बेदमालिनाय नमः। ओम रत्नाभरण समृताय नमः। ओम लम्ब यज्ञोपवीतनाय नमः। ओम चन्द्रश्रीकण्डलेपवताय नमः। ओम वरदाय नमः। ओम अभरदाय नमः। ओम चक्रिणाय नमः। ओम संघिनाय नमः। ओम कौस्तुभदीप्तवराय नमः। ओम श्रीवत्साङ्कितवक्षस्काय नमः। ओम लक्ष्मी संसृत हृतटाय नमः। ओम नीलोत्पल निभाकराय नमः। ओम शोणाम्बरसमाननाय नमः। ओम कोटि मन्मथ लावण्याय नमः। ओम चंद्रिका स्फीतपूरिताय नमः। ओम स्वदा स्वच्छोद्रपुण्ड्राय नमः। ओम कस्तूरी तिलकां चिताय नमः। ओम मुण्डरीकेक्षणाय नमः। ओम स्वच्छाय नमः। ओम मौलिशोभाविराजिताय नमः। ओम पद्मस्थाय नमः। ओम पद्मनाभाय नमः। ओम सोममण्डलकाय नमः। ओम बुधाय नमः। ओम वह्निमण्डलकाय नमः। ओम सूर्याय नमः। ओम सूर्यमण्डलसंस्थिताय नमः। ओम श्रीपदाय नमः। ओम भूमिजाननाय नमः। ओम विमलाद्यभिसंवृताय नमः। ओम जगत्कुटुम्बचरित्राय नमः। ओम रक्षकाय नमः। ओम कामितप्रदाय नमः। ओम अवस्थात्रयतन्त्राय नमः। ओम विस्पदेरस्वरूपवताय नमः। ओम ज्ञप्ताय नमः। ओम ज्ञेताय नमः। ओम ज्ञानगम्याय नमः। ओम ज्ञानातीताय नमः। ओम सुराधिकाय नमः। ओम ब्रह्माण्डान्तर्बहिर्व्याप्ताय नमः। ओम वेङ्कटाद्रिगदाधराय नमः। ओम श्री अलल्मेलङ्गा समेत श्री श्रीनिवास परब्रह्मणे नमः। ओम श्री लक्ष्मी वेङ्कटेशार्पणमस्तु। ओम श्रीये नमः। ओम लोकदात्रे नमः। ओम ब्रह्ममात्रे नमः। ओम पद्मनेत्राय नमः। ओम पद्ममुखे नमः। ओम प्रसन्नमुखपद्माय नमः। ओम पद्मकान्ते नमः। ओम बिल्ववनस्ताय नमः। ओम विष्णुपत्रे नमः। ओम विचित्रक्षोभदारण्ये नमः। ओम पृथुसुरोण्ये नमः। ओम पक्वबिल्वफलाभीनतुङ्गस्तन्ये नमः। ओम सुरक्तपद्मपत्रापकरपादतलाय नमः। ओम सुभारे नमः। ओम सुरत्नाङ्गरकेयूरकाञ्चीनोपरशोभिताय नमः। ओम यक्षकर्दमसंलिप्त सर्वाङ्गाय नमः। ओम कटकोज्ज्वलाय नमः। ओम माङ्गल्याभरणैश्चित्रे मुक्तारे विभूषिताय नमः। ओम ताटङ्गैरवतं चैश्च शोभमानमुखाम्बुजाय नमः। ओम पद्महस्ताय नमः। ओम हरिवल्लभाय नमः। ओम ऋग्गजसामरूपाय नमः। ओम विद्याय नमः। ओम अब्धिराय नमः। ओम श्रीमहालक्ष्मी नमः। ओम श्री पद्मावत्यै नमः। ओम श्रीं श्रीं श्रीयै नमः। ओम चरणं पवित्रं विदधं पुराणं येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूताः अतिपापान्नमराधन्तरेम लोकस्य द्वारमर्चिमत्पवित्रम् ज्योतिष्वभ्रारमान्यवो जागृवां सस्समिन्धते विष्णोर्यत्पारमां पदं हर्याप्या अनन्तरार सर्वस्तोमोतिधात्रमुत्तममद्भवति सर्वस्याप्ति सर्वस्य जित्यै सर्वमेव तेन आपनोति सर्वं जगति। हरिः ॐ। स्वामिनः स्वस्ति मन्त्राः सत्या सबला सन्ति भवन्तो महान्तो न गृह्णन्तु। तस्य श्रीदेवदेवस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपते पुरुषोत्तमस्य श्रीभूमिनीला पद्मावतीरमेत श्री श्रीनिवासस्वामिनः नित्यं पूर्णाराधनं पूजातति। भवन्तो महान्तो न गृह्णन्तु। नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवाः अहरगरविरुद्धाः पूजातति। भवन्तो महान्तो न गृह्णन्तु। प्रातराराधनाङ्गभूतराष्टोत्रे सहस्रनामार्चनेन भगवान् सर्वात्मकाः सर्वे जनाः सुखिनो विलसन्तु। सकलकल्याणसमृद्धिरस्तु।